ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डं सप्तषष्टितमः सर्गः। अराजकदुरवस्थावर्णनम्। आक्रन्दितनिरानन्दा साश्रुकण्ठजनाकुला अयोध्यायामवतता सा व्यतीयाय शर्वरीं व्यतीतायां तु शर्वर्याम् आदित्यस्योदये ततः समेत्य राजकर्तारः सभामीयुर्द्विजातयः मार्कण्डेयोऽथमौद्गल्यः वामदेवश्च काश्यपः कात्यायनो गौतमश्च जाबालिश्च महायशाः ये ते द्विजा सहामात्यैः पृथक्वाचमुदैरयन् वसिष्ठम् एवाभिमुखाः श्रेष्ठं राजपुरोहितम् अतीता शर्वरी दुःखाद् यानो वर्षशतोपमाम् अस्मिन् पञ्चत्वमापन्ने पुत्रशोकेन पार्थिवे स्वर्गदच्छ महाराजः रामश्चारण्यमाश्रितः लक्ष्मणश्चापि तेजस्वी रामेणैव गतः सः उभौ भरतशत्रुघ्नौ कैकेयेषु परन्तपौ पुरे राजगृहे रम्ये मातामहनिवेशने इक्ष्वाकूणाम् इहाद्यैव राजा कश्चिद् विधीयताम् अराजकं हिनो राष्ट्रं विनाशं समवाप्नुयात् नाराजके जनपदे विद्युन्माली महास्वनः अभिवर्षति पर्जन्यः महीं दिव्येन वारिणा नाराजके जनपदे बीजमुष्टि प्रकीर्यते नाराजके पितुः पुत्रः भार्या वा वर्तते वशे अराजके धनं नास्ति नास्ति भार्याप्यराजके इदमत्याहितं चान्यत् कुतः सत्यमराजके नाराजके जनपदे प्रविशन्ति सभां नराः उद्यानानि च रम्यानि हृष्टा पुण्यगृहाणि च नाराजके जनपदे यज्ञशीला द्विजातयः सत्राण्यन्वासते दान्ताः ब्राह्मणा संश्रितव्रताः नाराजके जनपदे महायज्ञेषु यज्वनः ब्राह्मणा वसुसम्पन्नाः विसृजन्त्याप्तदक्षिणाः नाराजके जनपदे प्रकृष्टनटनर्तकाः उत्सवाश्च समाजाश्च वर्धन्ते राष्ट्रवर्धनाः नाराजके जनपदे सिद्धार्था व्यवहारिणः कथाभिरनुरज्यन्ते कथाशीला कथाप्रियैः नाराजके जनपदे उद्यानानि समागताः सायाह्ने क्रीडितुं यान्ति कुमार्यो हेमभूषिताः नाराजके जनपदे वाहनैः शीघ्रगामिभिः नरा निर्यान्त्यरण्यानि नारीभिः सह कामिनः नाराजके जनपदे धनवन्तसुरक्षिताः शेरते विवृतद्वाराः कृषिघोरक्षजीविनः नाराजके जनपदे बद्धगण्डाविषाणिनः अटन्ति राजमार्गेषु कुञ्चरा षष्टिहायनाः नाराजके जनपदे शरान् सन्ततमस्यतां श्रूयते तलनिर्घोषः ईश्वस्त्राणमुपासने नाराजके जनपदे वणिजो दूरगामिनः गच्छन्ति क्षेममध्वानं बहुपन्यसमाचिताः नाराजके जनपदे चरत्येकचरो वशि भावयन्नात्मनात्मानं यत्र सायं गृहो मुनिः नाराजके जनपदे योगक्षेम प्रवर्तते न चाप्यराजके सेना शत्रून् विषहते युधि नाराजके जनपदे
हृष्टैः परमवाजिभिः नरा संयान्ति सहसा रथैश्च परिमण्डिताः नाराजके जनपदे नरा शास्त्रविशारदाः संवदन्तोऽवतिष्ठन्ते वनेषु पवनेषु च नाराजके जनपदे माल्यमोदकदक्षिणाः देवताप्यर्चनार्थाय कल्प्यन्ते नियतैर्जनैः नाराजके जनपदे चन्दनागरुरूषिताः राजपुत्रा विराजन्ते वसन्तैव शाकिनः यथा ह्यनुदका नद्यः यथा वाप्यतृणं वनम् अकोपाला यथा कावः तदा राष्ट्रम् अराजकम् ध्वजो रथस्य प्रज्ञानं धूमो ज्ञानं विभावसोः तेषां योनो ध्वजो राजा सदेवत्वमितो गतः नाराजके जनपदे स्वकं भवति कस्यचित् मत्स्या इव नरा नित्यं भक्षयन्ति परस्परं ये हि सम्पिन्नमर्यादाः नास्तिका छिन्न संशयाः तेऽपि भोगाय कल्पन्ते राजदण्डनिपीडिताः यदा दृष्टिः शरीरस्य नित्यमेव प्रवर्तते तथा नरेन्द्रो राष्ट्रस्य प्रभवः सत्यधर्मयोगो राजा सत्यं च धर्मश्च राजा कुलवतां कुलम् राजा माता पिता चैव राजा हितकरो नृणां यमो वैश्रवणो शक्रः वरुणश्च महाबलः विशेष्यन्ते नरेन्द्रेण वृत्तेन महता तद अहोत्तम इवेदं स्यात् न प्रज्ञायेत किञ्चन राजा चेन्न भवेल्लोके विभजन् साध्वसाधुनि जीवत्यपि महाराजे तवैव वचनं वयं नातिक्रमामहे सर्वे वेलां प्राप्येव सागरः सनक् समीक्ष्य द्विजवर्यवृत्तं नृपं विना राज्यमरण्यभूतं कुमारं इक्ष्वाकुसुतं तदान्यं त्वमेव राजानमिहाभिषिञ्च। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे अराजकदुरवस्थावर्णनं नाम सप्तषष्टितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।